బంగారాన్ని విడిపించి ఆ రోజు ఆన్లైన్ రేటుకి మేము కొంటాం. శర్మ గోల్డ్ కంపెనీ. अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कंदं सुराराधितं प्रथमो ज्ञानशक्त्यात्मा द्वितीय अग्निगर्भस्मृतियस्तु बाहुलेयश्चतुर्थकः गांगेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि ध्रुवं यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं स्कंदं सुराराधितं प्रथमो
षट्यात्मा द्वितीय स्कंद एव च अग्नि गर्भ स्मृति एकादशश्च सेनानिः गुहोद्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडश ज्ञानमाप्नुया
ప్రియతే విద్యా ధనార్థీ ధనమశ్నుతే యత్యత్ ప్రార్థయతే మత్యః తత్ సర్వం లభతే ధ్రువం యత్యత్ ప్రార్థయతే మత్యః తత్ సర్వం లభతే ధ్రువం తత్ సర్వం లభతే ధ్రువం తత్ సర్వం లభతే अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि शिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्यायेदीप्सितसिद्धिदं शिवसुतं कंदम सुराराधितम् प्रथमो ज्ञान शक्त्यात्मा द्वितीय स्कंद एव च अग्निगर्भ स्मृति अस्तु बाहुलेयस् चतुर्थकः गांगेय पंचमः प्रोक्तः षष्ठः शरवणोद्भवः केयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः धारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपे भक्ति संयुतः बृहस्पति समो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्या ज्ञानार्थी श्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि षड्वक्त्रं
नेत्रं सिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कंदं सुराराधितं प्रथमो ज्ञानशक्त्यात्मा द्वितीय स्कंद एव च अग्निगर्भस्मृति शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्म शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेद्भक्तिसंयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि शिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कंदं सुराराधितं प्रथमो ज्ञानशक्त्यात्मा द्वितीय स्कंद एव च अग्निगर्भस्मृतियस्तु बाहुलेयश्चतुर्थकः गांगेय पञ्चमः प्रोक्त षष्ठश्च नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजः
तेजश्च चतुर्दशः क्रौञ्च धारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेत् भक्ति संयुतः बृहस्पति समो बुद्ध्वा तेजसा ध्रुवम् यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते ध्रुवम् तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठ सिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कंदं सुराराधितं प्रथमो ज्ञानशक्त्यात्मा द्वितीय अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेद्भक्तिसंयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुया विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य
अस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्टसिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कंदं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीय स्कंद एव च अग्निगर्भस्मृतिस्तु बाहुलेयश्चतुर्थकः गांगेय पंचमः प्रोक्त षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारी स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपे भक्ति संयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्या ज्ञानार्थी ज्ञानमाप्नुय विद्यार्थी लभते विद्याम् धनार्थी धनमश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ट सिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कंदं सुराराधितं प्रथमो ज्ञानशक्त्यात्मा द्वितीय अग्निगर्भस्मृतिस्तु बाहुलेयश्चतुर्थकः गांगेय पंचमः प्रोक्तः
षष्टश्चरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः तारकारिः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेद्भक्तिसंयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्या ज्ञानार्थी ज्ञानमाप्नुय विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मर्त्यः तत्सर्वं लभते ध्रुवं तत्सर्वं लभते ध्रुवं तत्सर्वं लभते अस्य श्री सुब्रह्मण्य षोडश नाम स्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठ सिद्ध्यर्थे जपे विनियोगः षड्वक्त्रं शिखिवाहनं त्रिनयनं चित्राम्बरालङ्कृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमङ्कुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं स्कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीयः अग्निगर्भस्मृतीयस्तु बाहुलेयश्चतुर्थकः गाङ्गेयः पञ्चमः प्रोक्तः षष्ठः शरवणोद्भवः सप्तमः कार्तिकेयश्च कुमारश्चाष्टमस्तथा नवमः षण्मुखः प्रोक्तः स्मृतो दश एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपेद्भक्तिसंयुतः बृहस्पतिसमो बुद्ध्वा तेजसा ब्रह्मणं समः कन्यार्थी लभते कन्यां ज्ञानार्थी ज्ञानमाप्नुय विद्यार्थी लभते विद्यां धनार्थी धनमश्नुते यद्यत् प्रार्थयते मत्यः तत्सर्वं लभते ध्रुवं यद्यत् प्रार्थयते मत्यः
ಸತ್ಯಃ ತತ್ ಸರ್ವಂ ಲಭತೆ ಧ್ರುವಂ ತತ್ ಸರ್ವಂ ಲಭತೆ ಧ್ರುವಂ ತತ್ ಸರ್ವಂ ಲಭತೆ अस्य श्री सुब्रह्मण्य षोडशनामस्तोत्र महामंत्रस्य अगस्त्यो भगवान् ऋषिः अनुष्टुप् छन्दः सुब्रह्मण्यो देवता ममेष्ठसि शिखिवाहनं त्रिनयनं चित्रांबरालंकृतं शक्तिं वज्रमसिं त्रिशूलमभयं खेटं धनुश्चक्रकं पाशं कुक्कुटमंकुशं च वरदं हस्तैर्दधानं सदा ध्याये दीप्सितसिद्धिदं शिवसुतं कन्दं सुराराधितम् प्रथमो ज्ञानशक्त्यात्मा द्वितीय स्कन्द एव च अग्निगर्भस्मृति एकादशश्च सेनानिः गुहो द्वादश एव च त्रयोदशो ब्रह्मचारी शिवतेजश्चतुर्दशः क्रौञ्चधारी पञ्चदशः षोडश शिखिवाहनः षोडशैतानि नामानि योजपे ಪ್ರಾರ್ಥಯತೆ ಮತ್ಯಃ